संसृष्टं धनमभयं समापृतमस्मभ्यं दत्तां वरुणश्च मन्युः धियं दधाना हृदयेशत्रवः पराजितासो अवनिलयन्तां धन्वनागाधन्वनादिन्द्रियेमा धन्वना तीव्र समदोदयेम धनुष्शत्रोरपकां कृणोति धन्वना सर्वप्रदीशो जयेम ॐ शान्ति शान्ति शान्तिः वाकाङ्गपन्नां ध्यायेति सिद्धेनोपरमेश्वरो विष्णुचेच्छिवम् ब्रह्माण्डव्याप्तदेह वसुदेवरुचा भासमानामगण्डैः कण्ठे कालाः कपर्दाः कलिश्कलाश्चण्डकोदण्डहस्ताः रक्षारुद्राक्षमालासुलितं विशुष्यां भावामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवान् प्रयच्छन् हिरण्यवर्णः हिरण्ययातयोनेशस्य नमस्मै ఎవరైనా కొబ్బరికాయలు ఉన్నాయా नामनेश नामधेयस्य जया नाम्नी सात्विक नामधेयस्य श्रुति नाम्नी श्रेया नामधेयस्य सह कुटुम्बस्य रेड्डी नामधेयस्य रजिता नाम्नी अभिनय रेड्डी नामधेयस्य क्रांतिकिरण रेड्डी नामधेयस्य सह कुटुम्बस्य सौण्यनिगोत्रोद्भवस्य वेंकटय नामधेयस्य पद्मा नाम्नी हर्षगौड नामधेयस्य सह कुटुम्बस्य महालक्ष्मी नाम्नी ओंकारेश्वर नामधेयस्य सह कुटुम्बस्य अक्षन्तलगोत्रोद्भवस्य वेंकटय नामधेयस्य बायम्म नाम्नी श्रीनिवास नामधेयस्य निर्मला नाम्नी सह कुटुम्बस्य एलशेट्लगोत्रोद्भवस्य सवाङ्गस्य यजमानस्य श्रीमन्महाकाशी विश्वेश्वरदेवता सम्पूर्ण अनुग्रह करुणाकटाक्ष कृपावीक्षणफलप्रसादित्यर्थं आपादानभस्वलान्तपुरब्रह्माण्डमाविस्फुरज्योति स्फाटिकलिङ्गमूलरसनाब्दमेकमेषमणिषोरुद्रानुवागान्त्यपण्डः भाग्यदीप्सिद्धेन्द्रोपदं विप्रोविशुश्चेच्छिवं ब्रह्माण्डव्याप्तदेह वस्त्रैर्मरुका भासमाना भुजङ्गैः कण्ठे कालाः कलन्ताः कलशलासुचण्डकोदण्डहस्ताः रक्षारुद्राक्षमालासु रुद्रा श्रीरुद्रसूक्तप्रकटितविभवान् प्रयच्छन्तु सौख्यं ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यभूतोदैषवे नमः नमस्ते अस्तुधन्मने बाहुभ्यामुदते नमः यादैषुष्मदमा शिवं बभूवते धनुभो शिवा सुरव्यायातमतयां रुद्रमृडयायाते रुद्रशिवा तनुमुरघोरापापकाशिनीतयानस्तनुवा शन्तमया गिरिशन्ताविकाकशीयामिषं गिरिशन्तहस्ते विपरिशस्तवे शिवां गिरिशदां कुर्माहि पुंसेः पुरुषं जगतो शिवेन विश्वात्ता गिरिश तमोदैर्यो विषभो हि पुष्टसर्वा आन्यमहे सर्वा आस्याबुधान्यः असोयिस्तामुद्रसुमङ्गलः ये चे मागुन्द्रावितोरिक्षोऽस्त्र सहस्रशो वैशाखं भेडयीमहे असुव्योगसर्पदनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सदृष्टो व्रणयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीषुषेः अधो ये अस्मत्तानो हन्तेभ्यो करं नमः परं च धर्मस्सुभयोराज्ञयोश्च याप्सुदे हस्ते शवपराता भगवोपपावदस्य आर्गलोगोत्रोद्भवस्य सरोजनामधेयस्य श्रीनिवासरेड्डिनामधेयस्य विजयलक्ष्मीनाम्नी पगिडिपालगोत्रोद्भवस्य साईकुमारनामधेयस्य इन्दिरानाम्नी सह कुटुम्बस्य सहबान्धवस्य यजमानस्य सकलक्षेमस्थैर्य अक्षत्रगोत्रोद्भवस्य शोभनामधेयस्य रामसायनामधेयस्य मेघनानाम्नी सह कुटुम्बस्य पाण्डवगोत्रोद्भवस्य गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः वोर्भूतिगातभेषजं शुक्नम् अस्त्वद्विपदेः शं चतुष्पदेः सहस्रशीर्षः पुरुषः सहस्राक्षसहस्रपादः सभोमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्कुलं पुरुष ये वेदगो सर्वं यद्भूतं यच्छतोऽज्ञोः उदामृतत्वस्येषाणः यदन्नेनातिरोहते यदावानस्य महिमा अदोज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि पादस्यामृतो दिवि त्रिपादोद्भूते पुरुषः पादोऽस्येह भुवात्मनः ततो विश्वन्यग्रामदो शासनानशनैर्भीतस्माः विराडजायता विरुषेण हरिशारः देवायज्ञमदन्वद वसन्तोऽस्यासि धातुम् ग्रीष्मैष्मशरद्भिः सप्तास्यासन् परिधयः
त्रिसप्तस्समिधकृताः देवायत्यज्ञं तन्मानानावत्नं पुरुषं वसन्तं यज्ञं वरेषु प्रोक्षन् समग्रतः तेन देवाय तस्मात् सर्वभूतः कमण्डलमहाशोरोद्भवस्य वेङ्कटेश्वरनामधेयस्य स्वस्तिरस्पुनः स्वस्तिर्मानुषेभ्यः सहस्राक्षसहस्रपाद सहो विश्वतो गत्वा आद्यतिष्ठदशाङ्कुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं दाम्रदत्वस्येषानः यदन्नेनादिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतो दिवि त्रिपादोद्भवते पुरुषः पादोऽस्येह पुरात्मनः ततो विश्वं निद्रामतो शासनानशनीयभेतस्मात् विराटजायता विराजो अधिपूरुषः सजातो अत्यरिष्टत पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वत वसन्तो अस्यासि राज्यं ग्रीष्मैः शरद्भविः सप्तास्यासन् परिधयः त्रिसप्तस्समिधकृताः देवायज्ञं तन्वानाः बद्धः पुरुषं पगन्तं यज्ञं परेषु प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय दन्ता साध्याभ्यस्तये तस्मात् यज्ञात् सर्वविधः रुदस्सामानुजिह्निरे छन्दागुंसिजिह्निरे तस्मात् यजुस्तस्मात् जायता तस्मात् शिवा जायन्ता ये केशो मयादनः गावो हजिह्निरे तस्मात् तस्मात् अजायः यत्पुरुषं जगदभो कविधा व्यकल्पयन्नो मुखं किमस्य सो बाहु कावूरोपादावृश्यते ब्राह्मणोऽस्य मुखमासीतो बाहुराजपुरः गुरुपदस्य यद्वैष्णव्यो समवर्तत भव्यम्भो निर्दिशश्रोत्रातो तथा लोकागुं कल्पयन् वेदाहमेदं पुरुषं महाकपटिश्चापि गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीरा सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्मद्रुद्ररूपेभ्यः श्रीमन्महाशास्त्री विश्वेश्वरे गदाभ्यो नमः पार्वती पते हर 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 शंभो महादेवा जय बोलो काशी विश्वेश्वर स्वामी की जय बोलो काशी विश्वेश्वर स्वामी की जय बोलो काशी विश्वेश्वर स्वामी राधा कृष्ण भगवान की जय बोलो राधा कृष्ण भगवान की हर हर महादेव शंभो शंकर अम्मा काशी विश्वेश्वर देवताभ्यो नमः आनंद दिव्य मंगल नीराजनं संदर्शयामि नीराजनानन्तरमुखे शुद्धाचमने शंभो शंकर नमः शिवार्पणम् अन्नप्रणश्यन्ते प्रदक्षिणं पदे पदे पापोऽहं पापक्रमाणां पापात्मा पापसम्भवः त्राहि मां कृपया देवा शरणागतवत्सला पलकण्डे अंदर కూడా मम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष परमेश्वर नमो नमः शरणं मम కింద నేలంతాకి నమస్కారం చేసుకోండి స్వామికి జై బలో
कृष्ण हरे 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 राम हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम। प्रसाद दाता मंडव वेंकटनारायण सुभद्र मातरी।